Hare Krishna. Bhagavad Gita, 15th chapter. Om Parthaya Pradibodhidam Bhagavatam Narayanena Swayam Vyasena Gratitam Puranamunina Madhye Mahabharatam Advaidamritavarshiniം Bhagavatim Ashtadashaധ്യായിനീം अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सूर्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैः अहरहः पेबीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातम् अहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यां तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय सर्वधर्मान् परित्यज्य माम् एकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः गीताशास्त्रमिमं पुण्यं यत्पठेत् प्रयतः पुमान् विष्णोपदम् अवाप्नोति भयशोकादिवर्जितः गीताध्यायनशीलस्य प्राणायामपरस्य च नैव सन्धिः पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता भारतामृतसर्वस्वं विष्णोर्वक्ताद्विनिसृतं गीता गन्धोदकं पीत्वा पुनर्जन्मं न विद्यते सर्वोपनिषतो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महद एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एदो मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा
त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव बिभ्रद्वेणुं जडरपडयो शृङ्गवत्रे च कक्षे वामे पाणौ मसृणकबलं तत्फलान्यङ्गुलीषु तिष्ठन्मध्ये सपरिसुहृदो हासयन्नर्मविस्वैः स्वर्गलोके मिषति बुभुजे यज्ञमुग्बालकेली सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। सर्वधर्मान् परित्यज्य माम् एकं शरणं व्रज। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। गीताशास्त्रमिमं पुण्यं यत्पठेत् प्रयतः पुमान् विष्णोपदमवाप्नोति भयशोकादिवर्जितः। गीताध्यायनशीलस्य प्राणायामपरस्य च नैव सन्धिः पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। भारतामृतसर्वस्वं विष्णोर्वक्ताद्विनिसृतं। गीता गन्धोदकं पीत्वा पुनर्जन्मं न विद्यते। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः। पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महद। एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव। एदो मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। बिभ्रद्वेणुं जडरपडयो शृङ्गवत्रे च कक्षे वामे पाणौ मसृणकबलं तत्फलान्यङ्गुलीषु तिष्ठन्मध्ये सपरिसुहृदो हासयन्नर्मविस्वैः स्वर्गलोके मिषति बुभुजे यज्ञमुग्बालकेली सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।